ओम भद्रं कर्णे शृणुयाम देवा भद्रं पश्येमाकुर्यत्रा स्थिरैरङ्गे सस्वागं सकृद्रवसेमहि देवहितं यदायो सदमिन्नो सरिदोन्तिरेवायत्रा नसचक्र जरशङ्करा पुत्राशो यत पितरो भवन्ति मानो मध्यारेकतारिगन्तो अदितिर्योः अन्तरिक्षगन्मदितिर्माता सपिता सपुत्र स्वे देवा अदितिः पञ्चजनाः जातमदितिर्जनित्वं द्योः शान्ति अन्तरिक्षशान्ति पृथिवी शान्ति रापः शान्ति रोखदयः शान्ति वनस्पतयः शान्ति स्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेवि यतो यतः समीहते ततो नो अभयं कुरु संगः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु सर्वार्ष शान्तिर्भवतु शुभायमस्तु शुभमस्तु मङ्गलमस्तु ॐ शुकस्य गदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विघटो गणासो विहायकः धूम्रकेतु गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि अपठे शृणुयादपि विद्यारम्भेवाहेतो प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटस्यैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिवसिता सिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरति तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सर्वदा सर्वकारेषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनं हरे